श्री गुरुदेव नमः माया कल्पिता मात्रता मुखमृषा द्वैत प्रपंच आश्रय सत्य ज्ञान सुखात्मत श्रुति शिखोत् ठा खंड धीगोचरं नित्यम बंधवि धूननेन परमानंद एकातानात्मकं मोक्षम प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोद्धितः प्रतिकर्म व्यवस्थितोपपत्ति इति प्रकरणस्य अद्य अन्तिमः पाठो वर्तते अस्य प्रकरणस्य क्रमः कीदृशः आसीदित्युक्ते आदौ स्वकीयप्रक्रिया मतभेदेन निरूपिता तत्पश्चात् न्यायामृतकारैः तेषु तेषु प्रक्रियाविशेषेषु आक्षिप्तानां दोषाणाम् उद्धारार्थं सिद्धिकारैः यत्नः कृतः एतादृशाः बहवः प्रश्नाः एतावत्पर्यन्तम् अस्माभिः अवलोकिताः तेषां समाधानञ्च दृष्टम् अद्य अन्तिमः एकः प्रश्नः द्रष्टव्यः अस्ति तत्पश्चात् त तदयं निष्कर्षः इति कश्चित् ग्रन्थसन्दर्भो वर्तते तत्र पुनरपि निष्कृष्टा प्रक्रिया निरूप्यते एवं रूपेण अस्य प्रकरणस्य क्रमः वर्तते ह्यः अस्माभिः यत् पठितं तत् किञ्चित् संक्षेपेण स्मारयामि प्राधान्येन ह्यः अंशत्रयं दृष्टम् अवस्थाज्ञानं मूलाज्ञानाद्भिद्यते न वा इति विकल्पं कृत्वा पक्षद्वय विकल्पद्वयेऽपि न्यायामृतकारैर्दूषणम् उक्तं तस्य समाधानं गतकक्षायां दृष्टम् एवमेव वृत्या एकतदज्ञाननाशो वा सर्वतदज्ञाननाशो वा इत्यपि विकल्पः कृतः उभयथापि दोषः उक्तः तस्य समाधानं सिद्धिकारैः कृतम् अन्ततो गत्वा अमूर्तस्य अज्ञानस्य आवरणं वा संवेष्टनं वा कथं शक्यते इति प्रश्नः कृतः तत्र समाधानं सिद्धिकारैरुक्तं यत् कार्य अक्षमत्वगुणयोगेन इमानि पदानि तत्र प्रयुक्तानि सन्ति इमे सर्वेपि गौणप्रयोगाः करादिना कटादीनां संवेष्टनं यथा क्रियते तद्वत् प्रकृते वृत्या अज्ञानस्य संवेष्टनं क्रियते इति न अभिप्रायः किन्तु पटस्य यथा किं संवेष्टितस्य पटस्य यथा कार्य अक्षमत्वं भवति तद्वत् वृत्तिदशायाम् अज्ञानं स्वकीयं कार्यम् आवरणरूपं न करोति इत्येतावानेव अर्थः अत्र विवक्षितः अस्ति अन्ते अस्माभिः इयं पंक्तिः अवलोकिता आसीत् यथा हि उत्तेजक अभाव सहकृतस्य मनेः प्रतिबंधकतायां उत्तेजक सत्वे प्रतिबंध कार्य अक्षमत्वं चंद्रकांत मणिः दाहस्य प्रतिबंधकः किन्तु कीदृशः मणिः उत्तेजक अभाव सहकृतः मणिः दाहस्य प्रतिबंधकः तरी उत्तेजक अवसहृत मणे प्रतिबंधकता अंगीकृता उत्तेजक प्रतिबंध कार्यम न जायते तवत् केवलस्य अज्ञान आवारकर्तव्य नास्ति आवारक वृत्तिदशायाज्ञानम न कृत्वा वृत्त्यभावसहकृत अज्ञानस्य आवारकत्वं वर्तते वृत्तौ सत्यां अज्ञानेन तत्कार्यं कर्तुं न शक्यते इति इति एतावत्पर्यन्तं गते पाठे अस्माभिः चिन्तितम् अद्य अन्तिमः एकः प्रश्नो वर्तते अयं प्रश्नः पूर्वं शब्दान्तरैः पृष्टः एव इदानीं प्रकारान्तरेण पृच्छते किन्तु उत्तरं सर्वैः अस्माभिः अधिगतम् तदेव सिद्धिकारैः स्मार्यते तं प्रश्नं समाप्य निर्गलितः अर्थः प्रकृतस्थले कः अर्हति इति विवेकार्थं सिद्धिकारैः किञ्चित् प्रतिपादितं वर्तते पश्यन्तु प्रश्नः कः ननु चैतन्यस्य निरवयवत्वात् तदेकदेशेन प्रकाशो न युज्यते तत्र चैतन्यस्य निरवयवत्वं श्रुतिसिद्धं तर्हि चैतन्यस्य एक प्रकाशो भवति यदा एक आवरण भंगो भवति यदा एक देशे न नाशो भवति कटवत सम्वेष्टनम् या कापि प्रक्रिया स्वीकृताम् किंतु एक आवरण भंगो भवति अतः एक देशे प्रकाशते इति यत वेदांते न उक्तम् कुतः चैतन्यस्य को नाम एक देशः मेर तर्हि एकदेश एकदेशावच्छेदेन प्रकाशते इति वाक्यप्रयोगः अपि कर्तुं न शक्यते किल इति आशयः तत्र मध्ये शङ्का कर्तुं शक्यते निरवयवस्य आकाशस्य यथा तत्तद्घटावच्छिन्नत्वम् एकदेशः एकदेशः इत्यस्य अवयवः इति अर्थः न स्वीक्रियतां निरवयवस्याप्याकाशस्य घटावच्छिन्नत्वं यथा वर्तते तद्वत् निरवयवस्य चैतन्यस्य आगन्तुकपदार्थावच्छिन्नत्वं भवतु अयमेव एकदेशः इत्युक्ते एकदेशपदं पारिभाषिकं भवति आकाशस्य एकदेशो नाम आकाशस्य घटावच्छिन्नत्वं तद्वत् निरवयवस्य चैतन्यस्य एकदेशो नाम निरवयवस्य चैतन्यस्य तत्तद् इति भवतु तर्हि एकदेशेन आवरणभङ्गो भवति इति वक्तुं शक्यते किल इति मध्ये केनचित् शङ्का क्रियते किन्तु तत्र पूर्वपक्षी समाधानं वदति तर्हि न आगन्तुकपदार्थावच्छिन्नचैतन्यम् अनादि अज्ञानस्य विषयः भोः भवदुक्तप्रकारेण यदि आगन्तुकपदार्थावच्छिन्नं चैतन्यम् इति किञ्चित् चैतन्यं स्वीकृत्य पूर्वोक्तस्य प्रश्नस्य समाधानं त्वया क्रियते तर्हि आगन्तुकपदार्थावच्छिन्नचैतन्यावारकं किञ्चित् अज्ञानं भवितुमर्हति वा अज्ञानस्य अनादित्वम् अपि श्रुतिसिद्धं वर्तते अजामेकां लोहितशुक्लकृष्णाम् इत्यादि श्रुतिस्तत्र प्रमाणं तर्हि अनादिभूतस्य अज्ञानस्य विषयः आगन्तुकपदार्थावच्छिन्नं चैतन्यम् इति कथं भवितुमर्हति तर्हि यावत्पर्यन्तम् आगन्तुकपदार्थावच्छिन्नं चैतन्यं नास्ति तावत्पर्यन्तं विद्यमानम् अपि अज्ञानं निर्विषयं तिष्ठति इति खलु त्वया अङ्गीकर्तव्यमापतति किन्तु अज्ञानस्य सविषयकत्वात् निर्विषयमज्ञानं तिष्ठति इति वक्तुमेव न शक्यते यथा ज्ञानस्य सविषयकत्वं वर्तते तद्वत् अज्ञानस्यापि सविषयकत्वं वर्तते विषयम् अनिरूप्य अज्ञानं वा ज्ञानं वा निरूपयितुं न शक्यते भवता इदानीम् उच्यते आगन्तुकपदार्थावच्छिन्नचैतन्यावारकमज्ञानम् इति किन्तु इदं सम्यक् न यतोहि अज्ञानस्य अनादित्वं वर्तते ആഗന്തുക്കാർവിന്നൈതന്യ സാധിത്വം വർത്തേ അതൃശൈതോത്പത്ത് ഇതമജ്ഞാനം നിർവിഷയമാസീത് റായ വ്യം ഇതം നുജ്യത്തെ നിർവിഷയ ആവരണ അയോ നിർവിഷയം അജ്ഞാനം കം ആവൃണോതി യം ആവൃണോതി സഷയു വക്തൃം നിർവിഷയം അജ്ഞാനം ആവൃണോതി വക്യേ വ്യഹതിർ വേണേ നിർവിഷയ ആവരണ അ तर्हि तत्र एवं वक्तुं शक्यते वा प्राक् यदेव अनवच्छिन्नम् आसीत् तदेव पश्चात् अवच्छिन्नं जातं प्राक् यदेव अनवच्छिन्नम् आसीत् चैतन्यं तदेव पश्चात् अवच्छिन्नं जातम् इति यथा वक्तुं शक्यते तर्हि इयम् इमां प्रक्रियां स्वीकृत्य अज्ञाने कथं योजनीयम् इत्युक्ते प्राक् इदम् अज्ञानम् अनवच्छिन्नचैतन्यम् आवृणोति स्म यदा चैतन्यम् अवच्छिन्नं जातं तदानीं तदेव अज्ञानम् अवच्छिन्नं चैतन्यमावृणोति प्राक् अनवच्छिन्नचैतन्यावारकं यदज्ञानं तदेव पश्चात् आगन्तुकपदार्थावच्छिन्नचैतन्यावारकं जातम् इति वक्तुं शक्यते वा इत्युक्ते इदमपि वक्तुं न शक्यते तर्हि पश्यन्तु कः दोषो भविष्यति प्राक् निरवच्छिन्नचैतन्य आवारकम् अज्ञानं पश्चात् अवच्छिन्नचैतन्यावारकं जातम् इति यदि उच्यते तर्हि इदानीं किं भवति अवच्छिन्नचैतन्यावारकस्य अज्ञानस्य अधिष्ठानज्ञानेन नाशो भवति इदं तु तदेव अज्ञानं यत् निरवच्छिन्नस्य चैतन्यस्य आवरणं करोति स्म सम्यक् श्रद्धया अवगच्छन्तु निरवच्छिन्नचैतन्यावारकम् अज्ञानम् अधुना अवच्छिन्नचैतन्यम् आवृणोति इति उच्यते चेत् अज्ञाने भेदः नागतः तर्हि इदानीं यदेव अज्ञानं पूर्वं निरवच्छिन्नचैतन्यस्य आवरणं करोति स्म तदेव अज्ञानम् इदानीं सावत् अवच्छिन्नचैतन्यस्य आवरणं करोति इत्यस्यां स्थितौ अवच्छिन्नचैतन्यावारकस्य अज्ञानस्य तु अधिष्ठानतत्त्वसाक्षात्कारेण निवृत्तिर्भवति इति कृत्वा तदेव अज्ञानं यत् पूर्वम् अनवच्छिन्नचैतन्यविषयकमासीत् तद् अज्ञानम् अधुना नष्टं तर्हि पुनः सद्यो मोक्षः स्यात् इति क्लेशः अस्ति तदेव वदन्ति पूर्वपक्षिणः प्राक् अनवच्छिन्न आवरणम् एव इदानीम् अवच्छिन्न आवरणं जातम् इत्यपि न अवच्छिन्नचैतन्यज्ञानेन एव अनवच्छिन्न आवरणनाशापत्तेः पश्यन्तु पङ्क्तिः क्लिष्टा इति प्रतीयेत किन्तु तस्याः अर्थः तु स्पष्टः एव अस्ति यत् अज्ञानं पूर्वं निरवच्छिन्नचैतन्यम् आवृणोति स्म तदेव अज्ञानम् अधुना यत्किञ्चित् पदार्थावच्छिन्नं चैतन्यम् आवृणोति इति उच्यते चेत् इदानीम् अवच्छिन्नचैतन्यावारकस्य अज्ञानस्य अवच्छिन्नचैतन्यविषयकज्ञानेन नाशो भवति इति स्वीक्रियते चेत् तत् अज्ञानं नष्टम् तदेव अज्ञानं निरविश निरवच्छिन्नचैतन्यावारकम् आसीदिति कृत्वा तत्तस्य अज्ञानस्य निवृत्तत्वात् सद्यो मोक्षः स्यात् इति आपत्तिः वर्तते अतः भवदुक्तः पक्षः न समीचीनः एतेन प्राचीनाचार्यैः यदुक्तं तदपि निरस्तम् इति न्यायामृतकाराः वदन्ति प्राचीनाचार्यैः किम् उक्तमासीत् इत्युक्ते व्यक्तितः पूर्वं यथा जातिर्वर्तते तद्वत् विषये विषयात् प्राक् अज्ञानं वर्तते, प्राक वर्तते। इति उक्तमासीत् व्यक्तितः पूर्वं जातिर्वर्तते इति तार्किकैः अङ्गीक्रियते प्रलयकाले व्यक्तयः न सन्ति किन्तु घटत्वपटत्वादिजातयः तु सन्ति इति अवश्यम् अङ्गीकर्तव्यं यतोहि जातीनाम् अनादित्वं वर्तते उत्पत्तेः प्राक् अपि जातयः भवन्ति प्रलयकालेपि जातयः भवन्ति व्यक्तयस्तु तदा तदा उत्पद्यन्ते विलीयन्ते च तर्हि व्यक्त्युत्पत्तेः प्राक् यथा जातिर्वर्तते तद्वत् विषयात् प्राक् अज्ञानं वर्तते, प्राक वर्तते। इति अस्कीन आस्मा, आचार्य उदशुद्धम उक्तमास, यदपनीय तो चेक कथम उपनीय पूर्वोकर चैत पूर्व अज्ञान निरवच्छिन्न चैतन्य आवरण कौती स्म पश्चात अवच्छिचैतन्य आवरण इति विषयासी अन्यथा अज्ञानस्य निर्विषयत्व निर्विषयत्वं तु स्वीकर्तुं न शक्यते तर्हि पूर्वं निरवच्छिन्नविषयकमासीत् इदानीम् अवच्छिन्नविषयकं जातम् इति स्वीकर्तव्यमापतति अतः यत् प्राचीनैः आचार्यैः उक्तं तदपि निरस्तम् इति एतावत्पर्यन्तं पूर्वपक्षग्रन्थः वर्तते पश्यन्तु पङ्क्तिं पठामि ननु चैतन्यस्य निरवयवत्वात् तस्य एकदेशेन प्रकाशो न युज्यते अथ अथ इत्यनेन अवान्तरः शङ्काविशेषः केनचित् क्रियते अथ आकाशे इव तत्तदर्थावच्छिन्नत्वम् एकदेशशब्दार्थः आकाशस्य एकदेशः इति व्यवहारस्तु अस्ति शास्त्रीयः निरवयवस्य आकाशस्य एकदेशो नाम कः इत्युक्ते तत्तदर्थावच्छिन्नत्वम् इति यथा तत्र उच्यते तद्वत् प्रकृतेऽपि स्वीक्रियताम् इति केनचित् शङ्का क्रियते अथ आकाशे इव तत्तदर्थावच्छिन्नत्वम् एकदेशशब्दार्थः इति यदि स्वीक्रियते तर्हि न आगन्तुकपदार्थावच्छिन्नचैतन्यम् अनादि अज्ञानस्य विषयः तदानीम् अनादि अज्ञानस्य विषयः सादिचैतन्यम् इति वक्तुं न शक्यते कुतः तर्हि तत् प्राक् अज्ञानं कस्य आवरणं करोति स्म आवरणमेव न करोति इत्युक्ते निर्विषयकत्वं स्यात् इति निर्विषयस्य आवरणस्य अयोगात् अस्तु um अज्ञानस्य निर्विषयत्वं मास्तु एकं कार्यं कुर्मः प्राक् अनवच्छिन्नचैतन्यम् आवृणोति स्म अधुना तु अवच्छिन्नचैतन्यमावृणोति इति स्वीकुर्मः प्राक् अनवच्छिन्नावरणम् एव इदानीम् अवच्छिन्नावरणं जातम् इति वक्तुं शक्यते वा इत्यपि न कुतः तर्हि इदानीम् अवच्छिन्नचैतन्यावारक अज्ञानस्य तु अधिष्ठानदज्ञानेन निवृत्तिर्भवति तर्हि अनवच्छिन्नचैतन्यावारकं तदेव अज्ञानम् आसीदिति कृत्वा तस्यापि निवृत्तिर्भवति वस्तुतः तस्यापि इति सम्यक् न तस्य निवृत्तिर्भवति एकमेव अज्ञानं पूर्वं निरवच्छिन्नचैतन्यम् आवृणोति स्म इदानीं सा अवच्छिन्नचैतन्यस्य आवरणं करोति अवच्छिन्नचैतन्यावारकम् अज्ञानम् अधिष्ठानज्ञानेन शुक्तिज्ञानेन नष्टं तर्हि इदानीम् मोक्षः स्यात् इति उच्यते प्राक् अनवच्छिन्नावरणमेव इदानीम् अवच्छिन्नावरणं जातम् इत्यपि न अवच्छिन्नचैतन्यज्ञानेन इत्युक्ते अधिष्ठानज्ञानेन इत्याशयः अवच्छिन्नचैतन्यज्ञानेन एव अनवच्छिन्न आवरणनाशापत्तेः एतेन व्यक्तितः पूर्वं जातिः इव विषयात् पूर्वम् अज्ञानम् अस्ति इत्यपि निरस्तम् इति चेत् न एतावत्पर्यन्तं पूर्वपक्षः अस्ति समाधानं तु अस्माभिः प्राक् दृष्टं तदेव सिद्धिकारैः स्मार्यते किमित्युक्ते चैतन्यम् अनादि अज्ञानम् अपि अनादि अज्ञानस्य विषयः निर्विभागचितिरेव केवला तत्र युक्तिः का पूर्वसिद्धतमसः आश्रयो विषयश्च पश्चिमो न भवितुम् अर्हति इति यदुक्तं सा एव प्रक्रिया अस्माभिः स्वीक्रियते अनादि अज्ञानविषये अनादिचैतन्ये अनादेः अज्ञानस्य विषयः अनादिचैतन्यमेव वर्तते तस्मिन् अनादिचैतन्ये किं भवति तत्तदागन्तुकपदार्थावच्छेदः अभ्युपगम्यते आगन्तुकपदार्थो यथा यदा जायते तदानीम् अनादिचैतन्यम् अवच्छिन्नं भवति यथा अनादेः आकाशस्य घटावच्छिन्नत्वं तद्वदेव अनादिचैतन्यस्यापि तत्तदागन्तुकपदार्थावच्छिन्नत्वम् अस्माभिः स्वीक्रियते तर्हि इदानीं कः दोषो नास्ति अज्ञानस्य निर्विषयत्वं स्यादित्यादि दोषः न आक्षेप्तव्यः वर्तते अज्ञानं तु चैतन्यविषयकम् अनादिवर्तते चैतन्यस्य अपि अनादित्वं वर्तते तत्र क्लेशो नास्ति अनादि अज्ञान विषये अनादि चैतन्ये तत्तद आगंतुक पदार्थावच्छेदस्य अभ्युपगमात् पदार्थावच्छेदाभ्युपगमात् तत्र युक्तिः स्मार्यते आश्रयत्व विषयत्व भागिनी निर्विभाग चितिरेव केवला इति उक्तत्वात् तरिहि प्रक्रिया कथं निरूपणीया एकदेशेन आवरणाभिभवः कथं यदवच्छिन्न च वृत्तिः तदवच्छेदेनैव आवरण अपसरणात् न अनवच्छिन्नचैतन्यावरणभङ्गप्रसङ्गः यदवच्छेदेन वृत्तिर्जायते इत्युक्ते यद्विषयिणी वृत्तिर्जायते यदवच्छिन्नगोचरा घटाव घटागारा वृत्तिः यदि जायते तर्हि घटावच्छेदेनैव आवरणस्य अपसरणं करोति इति कृत्वा शुद्धात्मप्रकाशो वा सद्यो मोक्षः वा न आपादनीयः न अनवच्छिन्नचैतन्यावरणभङ्गप्रसङ्गः अत एव वृत्ति विषयावच्छिन्न वृत्तिविषयावच्छिन्नचैतन्यात् प्राक् अज्ञानम् अस्ति इति अभिप्रायेण विषयात् प्राक् अज्ञानम् अस्ति इति उक्तं विषयात् प्राक् अज्ञानम् अस्ति इत्युक्ते इदानीं विषयपदेन चैतन्यं न स्वीकर्तव्यम् चैतन्यस्य अवच्छेदकः विषयः पश्चादागतः इति अभिप्रायः तत्र विषयात् प्राक् अज्ञानमस्ति इत्यत्र विषयः चैतन्यरूपः स्वीकृतः चेत् अर्थः न अवगम्यते विषयता अज्ञान से चैतन्यमे अज्ञानं चैतन्यमें आवृणोती तैतन आगंतुक अवच्छेद क्रिय से सह पदार्थ अभी विषय की व्यवह्रिय वस्तु अज्ञान विषय घटपटाद नव अज्ञान विषय चैतन्ये तस्वैत घटपटादय अध्यस्ता घटपटादीनाषयत्व व्यवह्रिय तरी आगंतु का पदार अव्छेदक पश्चाद आगछति आगंक पश्चागती आगंुक पदार्थ चैतन्य अव्छेद करोती अप्राए विषया अज्ञानमस्ती यद्यप अज्ञान शुक्विंद चैतन्यवाकम व्यवहर्तव्यम तथा शुक्नमें व्यवह्रियलु सह गौण प्रयोग शुक्तिस्तु विषयत्वं चैतन्ये एव चैतन्य चैतन्ये विषय अज्ञानविषयत्वं चैतन्यनिष्ठा अज्ञानविषयता चैतन्ये यथा विषयता वर्तते तद्वदेव तद्वत् शुक्तिः अपि वर्तते तादात्म्यसम्बन्धेन इति कृत्वा शुक्तेः विषयतायाश्च सामानाधिकरण्यमागतं तर्हि शुक्तिः विषयतावच्छेदिका विषयतावच्छेदिकायाः शुक्तेः विषयत्वं गौणप्रयो गौण्यावृत्त्या वृत्त्या व्यवह्रियते अनेन अभिप्रायेण विषयात् प्राक् अज्ञानम् अस्ति इति उक्तं निर्विषयकमज्ञानमस्ति इति तस्य न अभिप्रायः निरवच्छिन्नचैतन्यविषयकमज्ञानं प्राक् अस्ति विषयः इत्युक्ते आगन्तुकपदार्थस्तु पश्चादागत्य अवच्छेदं करोति इत्येतावान् एव आशयः अत एव वृत्तिविषयावच्छिन्नचैतन्यात् प्राक् वृत्व्छि चैतन्यंवाषयावच्छि चैतन्यंवा वा पश्चादागच्छति यदा वृत्तिर्जा तदनीमे खलु वृत्विंद चैतन्यम की व्यवहर्म शक्यते यदा विषयो जायते तदीम सषय यैत अध्यस् तचतन विषयचतम अज्ञानमस्ति इति वृत्तिषयाविन्न विषयात् अज्ञान अज्ञानमस्ति इति प्राचीनैः आचार्यैः आचार्य अस्ति अतः पूर्व अस्मा भी या प्रक्रिया उक्ता तत्र कोपि दोषो नास्ति तस्मात् अधिष्ठान चैतन्यं स्वाध्यस्तं भासयति इति सिद्धम् एतावत् पर्यन्तं विषय समाप्तो वर्तते तदयं निष्कर्षः तदयं अत्र निष्कर्षः अयम् निष्कर्षः अस्माभिः स्मर्तव्यः वस्तुतः परिभाषायां इयं प्रक्रिया अस्ति अत्र केचन पारिभाषिकशब्दाः नूतनतया प्रयुक्ताः सन्ति ते अस्माभिः पूर्वं दृश्यत्वादिहेतूपपादनावसरे दृष्टाः एव किन्तु साक्षात् तेषां वर्णनम् अत्र अस्ति <coughs> पश्यन्तु तदयम् अत्र निष्कर्षः यद्यपि विषयप्रकाशकं विषयाधिष्ठानभूतं प्रमेयचैतन्यम् इदं ज्ञायते इदं सर्वं निगतव्याख्यातं वर्तते परिभाषायामपि एवमेव एव वर्तते विषय विषयाधिष्ठानभूतं विषयाधिष्ठान इत्युक्ते प्रमेय चैतन्यम विषय पदं प्रयुज्यते। चैतन्यम तु तस्य प्रमात्र इत्युक्ते प्रमात्र चैतन्यम तु प्रमाणं चैतन्यम तो प्रमाणम अर्थः प्रमाणपदस्य प्रमार्थ प्रमा चं नणचैतन्यं अंतकरण वृत्ति प्रमा जानम तत् कथमुक् व्युत्पत्ति तिंतनी प्रमीयते अनेन प्रमाण क्युस्पत्ति करणे ल्युट प्रत्यय स्वीक्रीय चेत प्रमा कण प्रमाण सिध्य किंतु प्रमीयते प्रमाण ल्युट प्रत्यय स्वीक्रीय चेत भाव नाम धाथ परि प्रमीयते प्रमार्थ

अन्तःकरणवृत्त्यवच्छिन्नं चैतन्यं तु प्रमाणम् एवं त्रिविधं चैतन्यम् अस्माकं परिचितमस्ति तथापि उपाधीनां भिन्नदेशस्थत्वे तत्र अपरोक्षव्यवस्था न स्यात् किन्तु अपरोक्षत्वं कदा स्यात् इति निरूपयन्ति तथा तथापि यदीय अन्तःकरणवृत्त्या विषयपर्यन्तं चक्षुरादिद्वारा निःसृतया यत्प्रकाशकं चैतन्यं यत्प्रमातृचैतन्याभेदेनाभिव्यज्यते तमेव स एव जानाति नान्यं नान्यो वा देवदत्तीय अन्तःकरणवृत्तिः चक्षुरादिद्वारा घटादिविषयपर्यन्तं गच्छति चेत् तत्र प्रमातृचैतन्यस्य प्रमाणचैतन्यस्य विषयावच्छिन्नचैतन्यस्य च एक्यं भवति उतह एक्यं भवति एकलोली भावः इति अत्र एकं पारिभाषिकं पदं प्रयुक्तमस्ति यत्र उपाधीनां एकदेशस्थत्वप्रयुक्त उपधेयानां ऐक्यं तत्र एकलोली भावः इति पदं प्राचीनैः आचार्यैः प्रयुक्तं वर्तते तर्हि यदा देवदत्तिय वृत्तिः घटविषयदेशपर्यन्तं गच्छति तदाकारेण परिणमते तदानिं देवदत्तः घटमेव जानाति स एव तमेव जानाति न अन्यः नान्यम् इति यथाक्रममन्वयः समीचीना पङ्क्तिरस्ति यत्प्रकाशकं चैतन्यं यत्प्रमातृचैतन्याभेदेन अभिव्यज्यते घटप्रकाशकं चैतन्यं विषयचैतन्यं घटावच्छिन्नं चैतन्यं यत् प्रमातृचैतन्याभेदेन अभिव्यज्यते देवदत्तचैतन्याभेदेन अभिव्यज्यते तमेव स एव जानाति तमेव घटमेव स एव जानाति देवदत्तः एव जानाति नान्यं न पटं नान्यः न यज्ञदत्तः इति अत एव अत्र अस्माकं पुस्तके पङ्क्तौ किञ्चित् शोधनमस्ति भवतां पुस्तके कथमस्ति इति पश्यन्तु अत इत एव एकवृत्त्युपारूढत्वलक्षण एकलोलीभावापन्नं प्रमातृप्रमाणप्रमेय भवति एकवृत्त्युपारूढत्वलक्षण एकलोली भावापन्नम् वृत्युपारूढत्वम् एकलोली भा एकलोली भावः इत्यस्य अर्थः वृत्तिप्रतिफलित प्रतिफलित चैतन्यम् यद् वर्तते तत् चैतन्यम् प्रमात्र चैतन्याभिन्नं विषय विषय चैतन्या च वर्तते एकलोली भावापन्नम् वर्तते त्रिविधम् चैतन्यम् यत् अस्माभिः प्रागुक्तम् तदधुना उपाधीनाम् एकं भवति इत्याशयः ततः तदवच्छेदेन अज्ञाननिवृत्तिः तद्विषयावच्छेदेनैव अज्ञाननिवृत्तिर्भवति ततः तदवच्छेदेन अज्ञाननिवृत्त्या निवृत्त्या भासमानं प्रमेयचैतन्यम् अपरोक्षं फलम् इति उच्यते इदानीं फलम् इति पदार्थस्य निरूपणम् अनया पङ्क्त्या क्रियते तत्र दृश्यत्वहेतौ किं नाम दृश्यत्वम् इति प्रश्नं कृत्वा ननु किमिदं दृश्यत्वम् इति प्रश्नं कृत्वा शोढाविकल्पाः तत्र न्यायामृतकारैः प्रदर्शिताः वृत्तिव्याप्यत्वं वा फलव्याप्यत्वं वा साधारणं वा कदाचित् कथञ्चिच्चिद्विषयत्वं वा स्व स्व स्वव्यवहारे स्वातिरिक्तसंविदपेक्षा नियतिर्वा अस्वप्रकाशत्वं वा इति सन्ति तत्र द्वितीयः विकल्पः फलव्याप्यत्वं फलविषयत्वं तत्र फलं नाम किम् इत्युक्ते पाठनावसरे पठितमासीत् इदं विषयावच्छेदेन भग्नावरणकचित् फलम् इत्युच्यते तस्य मूलम् अत्र लभ्यते विषयावच्छेदेन यस्याश्चितः आवरणभङ्गो जातः सा चित् भग्नावरणकचित् भग्नावरणकचैतन्यं विषयावच्छेदेन प्रमात्रवच्छेदेन आवरणभङ्गस्तु परोक्षस्थले अपि अस्ति इदानीं फलव्याप्यत्वं तु अपरोक्षस्थले एव वक्तव्यम् अतः विषयावच्छेदेन आवरणस्य भङ्गो जायते इति वक्तव्यं तदेव अत्र उक्तं ततः तदवच्छेदेन अज्ञाननिवृत्त्या निवृत्या भासमानं प्रमेयचैतन्यम् अपरोक्षं फलम् इत्युच्यते विषयावच्छेदेन यस्याः यस्य चैतन्यस्य आवरणं भग्नं तच्चैतन्यं फलम् अपरोक्षं फलम् इत्युच्यते तादृशफले फलव्याप्यत्वम् इत्युक्ते फलविषयत्वं घटपटादीनाम् अपरोक्षाणां विषयाणाम् इति अग्रिमपङ्क्तौ अस्ति तत् इत्युक्ते फलम् भग्नावरण फल फलं स्वयं भासमानं सत् स्वाध्यस्तं घटादि अपि भासयति इति तत् घटादि फलव्याप्यम् इति उपेयते इदं जातम् यन्निष्ठा यन्निष्ठा च यदाकारा वृत्तिर्भवति तन्निष्ठं तदाकारमज्ञानं सा नाशयति इति नियमात् प्रमातृप्रमेय उभयव्यापिनी अपरोक्षवृत्तिः स्वावच्छेदेन आवरणम् अपसारयति प्रकाशस्य स्वावच्छेदेन आवरण अप अपसारकत्वदर्शनात् तत्र अयं <coughs> कीदृशः विचारः आरब्धः अस्ति इति सम्यक् ज्ञातव्यम् इतः परं परोक्षापरोक्षस्थलयोः वैलक्षण्यं वक्तुं अयमुपक्रमः परोक्षस्थले प्रमात्रवच्छेदेन आवरणभङ्गो भवति अपरोक्षस्थले तु द्विविधम् अपि अज्ञानं निवृत्तं भवति इति वक्तव्यम् आवरणं तावत् द्विविधम् अज्ञानस्य द्वैविध्यं सिद्धान्ते अङ्गीकृतमस्ति प्रमातृनिष्ठम् आवरणं प्रमेयनिष्ठम् आवरणं प्रमातृनिष्ठम् आवरणं असत्त्वापादकम् अज्ञानम् इति वा असत्त्वापादकम् आवरणम् इति वा व्यवह्रियते विषयावच्छेदेन यद् आवरणं वर्तते तत् अभानापादकम् अज्ञानम् इति व्यवह्रियते तर्हि अपरोक्षस्थले द्विविधस्यापि आवरणस्य निवृत्तिर्भवति इति वक्तव्यं परोक्षस्थले तु विषयावच्छेदेन आवरणभङ्गो नास्ति अतः विषयः न भाति किन्तु प्रमात्रवच्छेदेन केवल केवलम् आवरणस्य भङ्गो भवति इति वक्तुं काश्चन पङ्क्तयः सन्ति मन्दं मन्दं समन्वयः कर्तव्यः अस्ति पश्यन्तु यन्निष्ठा च यदाकारा तन्निष्ठं तदाकारम् अज्ञानं नाशयति इति नियमात् प्रमातृप्रमेय उभयव्यापिनी अपरोक्षवृत्तिः स्वावच्छेदेन आवरणम् अपसारयति प्रकाशस्य स्वावच्छेदेन आवरण अपसारकत्वदर्शनात् यत्र प्रकाशो वर्तते तत्रैव तमः नास्ति अन्यत्र तमः भवितुमर्हति अयं प्रकाशस्य स्वभावः प्रकाशः यत्र वर्तते तत्र तमसः नाशं करोति अन्यत्र विद्यमानस्य तमसः नाशं कर्तुं न शक्नोति तर्हि इदानीम् अन्तःकरणवृत्तिः प्रकाशरूपा इत्युक्ते जन्यज्ञानत्वेन विवक्षिता केवलं वृत्तिः ज्ञानं न वृत्तिप्रतिफलितचैतन्यं किन्तु इदानीं तन्मनसि निधाय एव वृत्तिः इति पदं प्रयुज्यते अस्माभिः प्रमाणचैतन्यं वस्तुतः तत् तर्हि यत्र सा वृत्तिर्वर्तते तदवच्छेदेन आवरणस्य निवृत्तिं करोति इदानीम् अपरोक्षस्थले सा वृत्तिः कुत्र वर्तते इत्युक्ते विषयदेशे वर्तते प्रमाता कुत्र वर्तते सोऽपि विषयदेशे वर्तते तर्हि प्रमातृ प्रमातृचैतन्यावारकं यत् असत्त्वापादकमज्ञानं विषयावच्छिन्नचैतन्यावारकं यत् अभानापादकम् अज्ञानम् उभयं यत्र वर्तते तत्रैव प्रमाणचैतन्यमपि वर्तते तर्हि तत्रत्यं तमः नश्यति इत्युक्ते प्रकाशः यत्र वर्तते तत्रैव तमसः नाशङ्करोति इतिवत् प्रकृते ज्ञानं यत्र वर्तते तत्रैव अज्ञानस्य नाशं करोति तर्हि अपरोक्षस्थले द्विविधमपि अज्ञानं नश्यति यतोहि यत्र तद् अज्ञानम् आसीत् तत्रैव वृत्तिरूपः प्रकाशो वर्तते यन्निष्ठा प्रमातृनिष्ठा यदाकार घटाकार वृत्तिर्भवति तन्निष्ठं प्रमातृनिष्ठं तदाकारं घटविषयकम् अज्ञानं सा नाशयति इति नियमात् प्रमेय उभयव्यापिनी अपरोक्षवृत्तिः स्वावच्छेदेन आवरणम् अपसारयति किन्तु स्वावच्छेदेन आवरणं यदा अपसारयति तदानीं विषयदेशावच्छेदेनापि आवरणम अपसृतम एव भवति यतो हि अधुना देशः समानो वर्तते स्वावच्छेदेन आवरणं अपसारयति कुतः प्रकाशस्य स्वावच्छेदेन आवरण अपसारकत्व दर्शनातः अतः प्रमात्रवच्छिन्नस्य असत्त्वावरणस्य प्रमेयवच्छिन्नस्य अभानावरणस्य च अपसरणात् घटो यम्मे स्फुरति इत्यादि अपरोक्ष व्यवहारः तादृशस्थले अयं घटः स्फुरति अयम् इति अपरोक्षः घटः इति बोधयितुं पदं प्रयुक्तमस्ति घटोऽयं मे स्फुरति इति व्यवहारो भवति तत्र प्रमात्रवच्छेदेन विद्यमानम् आवरणं यत् असत्त्वापादकं तस्यापि निवृत्तिरस्ति विषयावच्छेदेन आवरणं यत् अभानापादकम् अज्ञानं तस्यापि निवृत्तिरस्ति अतः घटोऽयं स्फुरति इत्यादिव्यवहारः अपरोक्षस्थले परोक्षस्थले तु किमस्ति वृत्तेः चक्षुरादिद्वारा विषयपर्यन्तं गमनं नास्ति तर्हि विषयावच्छेदेन आवरणस्य भङ्गो न भवति किन्तु प्रमात्रवच्छेदेनैव आवरणस्य भङ्गो भवति तर्हि वह्निर्मया ज्ञायते इति वक्तुं शक्यते वह्निः प्रकाशते वा भाति वा इति वक्तुं न शक्यते इति अग्रिमपङ्क्तौ उच्यते परोक्षस्थले तु इन्द्रियसन्निकर्षलक्षणद्वाराभावात् अन्तःकरणनिस्सरण अभावेन विषयपर्यन्तं वृत्तेः अगमनात् विषयावच्छिन्नप्रमेयचैतन्येन सह प्रमातृचैतन्यस्य एकवृत्त्युपारूढत्व अभावेन तत्र वृत्तिप्रतिफलितचैतन्यमस्ति किन्तु वृत्तिः कस्मिन् देशे वर्तते अधुना अस्त्र प्रमातृ प्रमातृदेशे एव वर्तते न तु प्रमेयदेशे तर्हि प्रमेय चैतन्यस्य विषय चैतन्यस्य वृत्ति प्रतिफली नास्ति इति विश, विशेषः अत्र वर्तते परोक्षस्थले स्थले किं जातम् विषयेण सह इंद्रिय सन्निकर्षो नास्ति इति कृत्वा चक्षुरादिद्वारा द्वारा विषय पर्यन्तं वृत्तिर् न गच्छति तर्हि विषयावच्छिन्नं यत् प्रमेय तेन सह प्रमातृ चैतन्यस्य अभेदो न आवरणस्य भंगो नास्ति इति उच्यते वृत्ते विषय पर्यत वृत्ते गमना विषयावच्छिन्न प्रमेय चैतन्येन सह प्रमात्र चैतन्यस्य एक वृत्त्युपारूढत्व अभावेन अपरोक्षतया अभिव्यक्त्य भावेति अपरोक्षतया विषयावच्छ तत्र विषयावच्छिन्न चैतन्यावारकस्य अज्ञानस्य नाशो न जातः इति कृत्वा विषयावच्छेदेन चैतन्यं न अपरोक्षतया अभिव्यक्त्यभावेऽपि प्रमातृप्रमाणचैतन्ययोः एकलोलीभावापत्या प्रमात्रवच्छिन्नम् असत्त्वावरणमात्रं निवर्तते अत्र त्रयाणाम् एकलोलीभावो नास्ति किन्तु द्वयोरेव एकलोलीभावो वर्तते तर्हि प्रमात्रवच्छेदेन यदज्ञानमासीत् असत्त्वावरणं तदेव अत्र तद्मात्रं निवर्तते इति उच्यते स असत्त्वावरणमात्रं निवर्तते तावन्मात्रस्य वृत्त्यवच्छिन्नत्वात् इति इदमेव अस्याः प्रक्रियायाः प्रामाणिकत्वमस्ति वा इत्युक्ते अस्ति इदमेव तत्र विवरणेऽपि निरूपितमिति इदमेव सुषुप्तिव्यावृत्तिशब्देन विवरणाचार्यैः व्याख्यातम् तत्र अस्माभिः सिद्धान्तलेशसङ्ग्रहपठनावसरे इयं पङ्क्तिः दृष्टा आसीत् विवरणे इदमुक्तमिति दि दीक्षितेन्द्राः कोट् कुर्वन्ति अनुमेयादौ सुषुप्ति व्यावृत्ति दर्शना इति विवरण वाक्यम सिद्धांत लेश संग्रह उदाहरतम कह विशेष अस्ति तत्र इत्युक्ते सुषुप्ति व्यावृत्ति शब्देन इदमेव उक्तम इति अस्ति पश्यन्तु कः अर्थः प्रत्यक्ष विषयः जागर्ति अनुमितिस्थले स्थले विषयः सुषुप्तो नास्ति तरी मध्य मध्यावस्था काचित् वर्तते इति अभिप्रायः प्रत्यक्ष स्थले विषय जागृति असत्वावर्णम वर्त, वर्त, संग्ण संग्ण तो तो वर्त है अभावत्म वर्त है अतः विषय सब्य जागृति सम्यक प्रकाशते भाति तरी अद सुषुप्त तथा सुषुप्त नकम्ञानम वर्त है सुषुप्त नाती न्ये चेत सुषुप्त वक्त शक्य किन्तु विवरणाचार्यैः किमुक्तम् अनुमेयादौ सुषुप्तिव्यावृत्तिः इत्युक्ते परोक्षस्थले विषयः न सुषुप्तो वर्तते इति गौणप्रयोगः तैः कृतः प्रत्यक्षस्थले विषयः जागर्ति अनुमितिस्थले तु विषयः स्वप्नावस्थापन्नः वर्तते सुषुप्तः इति न वक्तव्यं किञ्चिदज्ञानं तु तत्रापि निवृत्तं वर्तते इति इदमेव सुषुप्तिव्यावृत्तिशब्देन विवरणाचार्यैः व्याख्यातम् विषयावच्छिन्न अभानावरणतत्कार्यसद्भावे अपि प्रमात्रवच्छिन्न असत्त्वावरणनिवृत्त्या अनुमानादौ व्यवहारोपपत्तिः अनुमिति ज्ञानं जायते चेत् व्यवहारो भवति न वा व्यवहारो भवति किन्तु कीदृशः व्यवहारः भवति तत्र विषयावच्छेदेन आवरणभङ्गो न जातः अभानावारकम् अज्ञानं तथैव वर्तते प्रमात्रवच्छेदेन केवलम् आवरणभङ्गो जातः तर्हि व्यवहारः उपपद्यते किन्तु कीदृशः व्यवहारः इति वदन्ति अत एव जानामि अहं पर्वते वह्निरस्ति इति स तु कीदृशः इति मे न भाति भाति इति कदा व्यवहारः यदा विषयावच्छेदेनापि आवरणस्य भङ्गः अस्ति तदानीमेव भाति इति व्यवहारः तावत्पर्यन्तं किं वक्तव्यं ज्ञायते मया अहं तत्र पर्वते वह्निरस्ति इति अहं जानामि किन्तु सः वह्निः कीदृशः तस्य परिमाणं किं तस्य रूपं किं तेन किं कार्यं क्रियते इदं सर्वं ज्ञातुं न शक्यते विषयावच्छेदेन आवरणभङ्गो नास्ति इति कृत्वा अत एव जानामि अहं पर्वते वह्निरस्ति इति स तु कीदृशः इति मे न भाति इति व्यवहारः अनुमित्यादिस्थले हा तर्हि इदानीं विवे तत्र विविक्ततया इदं ज्ञातव्यं त्रयाणाम् एकलोलीभावे अपरोक्षत्वं द्वयोः एकलोलीभावे तु परोक्षत्वम् इति न सङ्करः परोक्षापरोक्षव्यवस्था सम्यक् उपपादयितुं शक्यते त्रयाणाम् एकलोलीभावे अपरोक्षत्वं विषयस्य द्वयोरेकलोलीभावे तु परोक्षत्वं तर्हि ज्ञानस्य तु वृत्तिरूपज्ञानस्य तु सर्वदा अपरोक्षत्वं वृत्तिरूपज्ञानस्य सर्वदा अपरोक्षत्वं भवति यतोहि तत्र विषयोऽपि वृत्तिः प्रमाणचैतन्यमपि वृत्तिः प्रमातृचैतन्यं यत्र वर्तते तत्रैव प्रमाणचैतन्यमपि वर्तते इति कृत्वा ज्ञानं तु सर्वदा अपरोक्षम् एव वर्तते इति इति जातम् इदानीं कः सम्बन्धः वृत्तेः विषयेण सह कः इति तत्र तत्र भिद्यते इति वदन्ति वृतेश्च तत्र पङ्क्तौ किञ्चित् वृत्तिरूपज्ञानस्य ज्ञाता प्रमाता तु न भवति साक्षी एव अस्तु वृत्तिस्र्वदा अपि प्रत्यक्षा इति नाम इदानीं वृत्तिरपि ज्ञानस्य विषयः इति वक्तव्यं खलु ज्ञानस्य विषयः इत्युक्ते वृत्तेर विषयः इति मास्तु साक्षणः विषयः अपि ज्ञानविषयः एव वृत् तैः वृत् विथ... वृत्तिः यदा विषयः भवति तर्हि तस्य तस्याः वृत्तिः ज्ञाता प्रमाता भवितुं न साक्षी कें अ्राएण वदंत अंतक चैतन्यमस्तु अंतकोपहित चैतन्यम की अभी प्राएं किंतु तस्व साक्षिण अशिष्टे प्रमाहार पश्य पदार्थो न भिद्यते कवल विवक्ष <laughs> भिद्यकते अतक विशेषण विवक्षायां तदेव चैतन्यं प्रमापदेन व्यपदिश्यते अंतक उपाधिवक्षायादतन्यम साक्षी उच्य चैतन्यं तदेव विवक्षा कवलम भिद्य है प्रमात्व अंतकैशिष्यमेक्षित अपेक्षित साक्षित्में अंतक उपहितपेक्षित पदाथ सदार प्रमाता कस्चि वर्त है साक्षी कस्चिदन वर्तयो न अंतर सुशुक्ति काले

अवद्याशेषण न विवक्षत उपाधि विवक्षित एतावन अर्थ एंटिटी एंटिटी तदे चैतन्यं तद वर्त तस्वीर विशेषण अवद्या उपधिर्भवती अवद्याग्त साक्षी व्यवहर्तव्यम प्रमाचतन व्यवहर्तव्यम भेद पदार्थो न भिदे

यदा अविद्यायाः अन्तःकरणस्य वा उपाधित्वेन विवक्षा तदानीं तदवच्छिन्नं चैतन्यं साक्षी इति व्यवह्रियते तर्हि साक्षी अन्यः प्रमाता अन्यः साक्षिणा प्रमाता भास्यते इति व्यवहारो नास्ति मया तु एतावत्पर्यन्तम् अयं व्यवहारः न दृष्टः प्रकरणग्रन्थेषु नास्ति प्रायः प्रथमपरिच्छेदेऽपि सिद्धेः प्रथमपरिच्छेदे साक्षिणा प्रमाता गृह्यते इति मया न दृष्टमस्ति द्वितीय परिच्छेदे वस्तुतः साक्षी स्वरूप वर्णनार्थम एकम प्रकरण अस्ति तदेतावता न अवलोकितम अस्ति मया सपोज सपूर, एक टॉर्च अस्ति मिरर अस्ति टॉर्च प्रकाश मिरर मध्य प्रतिफलितम अस्ति प्रतिफलितम प्रकाश प्रतिफलित प्रकाश प्रमाता टॉर्च प्रकाश डायरेक्ट साक्षी अस्ति दिस एनालॉजी इदं तु अत्यंतं विलक्षणं खलु जातम्

प्रमाणचतन्युक्त अंतकृत्विंद चैतन्यं अंतक अंतकृतो प्रथमतः अभेद कि वैलक्षण्यमस्तर अंतकृतो तादात्म्यं एक मन अतत्सव मनस वृत्य शक्य है स्म खल शुक्ला कित मन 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 सेम्यसंबंधन वर्त है अस्म विविच्य व्यवहार क्रियव तत्र पदार्थानां भेदो न आयाति तावता तथापि इदमहं पृच्छामि तत्र अग्रिमे सप्ताहे एव गुरुचरणाः लभ्यन्ते तत्र पृच्छामि साक्षिणा प्रमाता गृह्यते इति यदि व्यवहारः अस्ति तर्हि तस्य व्यवहारस्य कः विषयः इति अवश्यं पृच्छामि एकवारम् इदानीं किं जातं त्रयाणाम् एकलोलीभावे अपरोक्षत्वं द्वयोः एकलोलीभावे कुत्र कुत्र तु परोक्षत्वम् इति न सङ्करः असाङ्कर्येण सर्वोऽपि व्यवहारः सम्यक् निर्वोढुं शक्यते इदानीम् अग्रिमपङ्क्तौ मम पुस्तके पङ्क्तिशोधनमस्ति भवतां पुस्तके कथमस्ति इति पश्यन्तु वृत्तेश्च विषयेण सह इति अस्ति विषयेण सर्वम् इति मम पुस्तके मुद्रितमस्ति सः समीचीनः पाठो न वृत्तेश्च विषयेण सह साक्षादेव अपरोक्षस्थले सम्बन्धः वृत्ति वृत्तिषयो कस्सबंध संयोगाद साक्षा संबंध वक्त शक्य है संयोग संयुक्तसमे वदू तद्वदस्मा संयोग संयुक्त संयुक्तदात्मताम्यं तादात्म्यंतिषयक्षस्थले वृत्ते साक्षा संबंध वक्त शक्य केरोक्षस्थले तो परंपरासंबो वक्तव्य वृत्तिषयो कचिद संबंध अपेक्षित अपरोक्षस्थले साक्षा सबंध संयोगा शक्य है परोक्ष स्थले का संबंध हो भवतु इत्युक्ते परोक्ष स्थले तु अनुमिते हे अनुमेये न तद्व्याप्य ज्ञान जन्यत्वं संबंधा अनुमिति हि इत्युक्ते थी अनुमिति वृत्ति हि अनुमिति वृत्ते हे अनुमेये न साध्ये न सह कहा संबंधा तद्व्याप्य ज्ञान जन्यत्वं तद् इत्युक्ते अनुमेयं साध्यं तद्व्याप्यं इत्युक्ते हेतुः तद् वृत्तौ वर्तते ततः व्याप्य ज्ञान जन्यत्वं इति संबंधः अनुमिति रूप वृत्तेः अनुमेयेन वन्हिनासः तद्विष तद्व्याप्त ज्ञान जन्यत्वं संबंधः <laughs> इति उक्ते संबंधो न अस्ति इति वक्तुमेव कः संबंधः संबंधो न अस्ति एतादृशः পরম্পরা संबंधः परोक्ष वर्तते अस्तु शाब्द्याः वृत्तेः शाब्दीवृत्तिः इत्युक्ते शाब्दबोधात्मकं ज्ञानमिति तर्हि शाब्द्याः वृत्तेः विषयेण सह इदानीं विषयः कः इत्युक्ते तत्र एवं क्रमः पदज्ञानं तु करणं द्वारं तत्र पदार्थीः शाब्दबोधस्फलम् इदानीं शाब्दबोधः इत्यत्र अनधिगतः अंशः कः भासते यतोहि पदज्ञानानन्तरं पदार्थाः ज्ञायन्ते एव यदि पदार्थज्ञानं पूर्वमेव अस्ति शाब्दबोधे नूतनं किं भासते यत् पूर्वं नावगतं तादृशं किं शाब्दबोधे भासते इत्युक्ते उपस्थितानां पदार्थानां परस्परं यः संसर्गः स एव <coughs> शाब्दबोधस्थले अनधिगतः विषयः तर्हि संसर्गो वाक्यार्थः पदार्थज्ञानं तु पूर्वमेव जातम् पदज्ञानानन्तरं द्वितीयं स्टेप् पदार्थज्ञानं तर्हि शाब्दबोधः इत्युक्ते उपस्थितानां पदार्थानां परस्परं संसर्गः सम्बन्धः तर्हि सह शाब्द्याः वृत्तेः कस्सम्बन्धः इति उच्यते शाब्द्याः संसर्गेण सह तदाश्रयवाचकपदजन्यत्वं तत्पदेन तद संसर्गः तदाश्रयः पदार्थः तद्वाचकं पदं तज्जन्यत्वं तद शाब्द्याः वृत्तेः वर्तते शाब्द्याः वृत्तेः शाब्दबोधात्मकज्ञानस्य संसर्गेण वाक्यार्थेन सह कः सम्बन्धः तदा तदाश्रयवाचक पदजन्यत्वम् इति अस्तु स्मृते स्मर्तव्येन सह कस्सम्बन्ध तद्विषय अनुभव जन्यत्वम् घटस्मृति वर्तते घटस्मृति रूपं ज्ञानं मृत्ति रूपं ज्ञानं तस्य स्मर्तव्येन घटेन सह कस्सम्बन्ध तद्विषय अनुभव जन्यत्वम् तत्पदेन घटः घट विषयक अनुभव तज्जन्यः संस्कारः तज्जन्यः अनुमितिः तर्हि तद्विषाय अनुभव जन्यत्वम् स्मृतये हे स्मर्त्तव्ये न घटपटादिना सह संबंधः एवम् अन्यत्राभिपरंपरां संबंधः एव इति परोक्षां परोक्षविभागः अपरोक्षस्थले व्रत्ते हे विषाये न सहसाक्षात् संबंधः परोक्षस्थले तु परंपरां संबंधः अतः असांकर्ये सर्वोपि सर्वोपी कर्तुं शक्यते विस्तरेण व्युत्ता अस्म इक्रिया सिद्धांतिंदौ इद पूर्वोक रीत इति वच मैं विस्तरेण इंब प्रक्रिया अ्रंथे उपादीता वर्त वर्तते तर्हि तमपि वर्त हैमें ग्रंथ इति विस्तरेण व्युत्ता अस्माभिः इयं प्रक्रिया तस्मात् विषयस्य मिथ्यात्वे अपि प्रतिकर्म व्यवस्था उपपन्ना इति विषय तथा आरब्ध आसी विषय से मिथ्याभूत पदार्थ से तो ज्ञातसत्ताक वर्तवें प्रातिभासीक यहासमात्रशर वर्त है तदवटादी प्रपंच से मिथ्याम स्वीक्रीय चेत प्रतिभासमात्रशरी सिया तरी इंद्रिसर्षाधीना व्यवस्था न सीट खलु आरंभ है तर्हि तस्य प्रश्नस्य समाधानमुक्तमेव इदानीं तत् पुनः स्मार्यते तस्मात् विषयस्य मिथ्यात्वेऽपि पूर्वोक्तरीत्या प्रतिकर्मव्यवस्था उपपद्यते इति दिक् इति दिक् इत्युक्ते दिक्प्रदर्शनं मया कृतम् एवमेव अन्ये प्रश्नाः सन्ति चेत् अनया दिशा चिन्तनं कर्तव्यं समाधानं स्वयम् अन्वेष्टव्यम् इति अद्वैतसिद्धौ प्रतिकर्मव्यवस्थोपपत्तिः इति एकं महत् प्रकरणं समाप्तम् अस्माभिः एतावत्पर्यन्तं ज्ञाननिवर्त्यत्वान्यथानुपपत्तिः अज्ञानलक्षणं प्रतिकर्मव्यवस्थोपपत्तिः इति प्रकरणत्रयं दृष्टम् इदानीं दिनद्वयं वर्तते तत्र किञ्चित् प्रकरणं चिन्तनीयम् एतैराचार्यैस्तु एकजीववादः इति तत्र सजेशन् कृतमस्ति किन्तु तत्र कः क्लेशः इत्युक्ते इदं प्रकरणम् एतेषां छात्राणां सिलेबस् मध्ये नास्ति अतः तत्प्रकरणं तु वक्तुं न शक्यते अतः सिलेबस् मध्ये विद्यमानं किञ्चित् अल्पं प्रकरणं वक्तव्यम् इति आदेशो वर्तते अतः तदेतावता मया न निश्चितं किन्तु एकं लघुप्रकरणं दिनद्वयाभ्यन्तरे यत् समापयितुं शक्येत तादृशं किञ्चित् प्रकरणम् अस्माभिः द्रष्टव्यम् अस्ति अन्तिमे दिने उपसं समारोपकार्यक्रमः अस्ति चेत् तु इतोपि क्लेशः तद् लघुप्रकरणमपि न समाप्येत तथापि पश्यामः यदि कोपि प्रश्नः अस्ति तर्हि अवश्यं पृच्छन्तु अन्यथा वस्तुतः 5 मिनिट्स वर्तते तो मया किमपि अन्यत न दृष्टमस्ति अस्तु तर्हि समापयामः स्वः एकं नूतनं प्रकरणं तस्यां माया कल्पितं मात्रता मुखंृषाद् द्वैतप्रपंचाश्रयः सत्यज्ञानसुखात्मक श्रुतिशिखोत्था खंडधीगोचरः मिथ्याबन्धवि धूननेन परमानंदैकतानआत्मकम् नो हम प्राप्त इवश्वयम विजय थे विश्व जिता सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णायते नमः रामकृष्णायते